स्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि दिव्येषामन्नं वायुश्चरोत् उर्वारुकमिव बन्धनान् मृत्योर्लुक्षीषाभुवयस्तिषुः यक्ष्मामयं मे भगवत्तरः आय विष्णवे मृत्युर्मे विशान्तकः मे श्रुतिश्च मे ज्योतिश्च ओजश्च मे सहश्च मे भामश्च मे महिमा च राहुया च मे जगिष्यमाणं च मे ऋतं च मे वित्तं च मे वेद्यं च मे इत्रं च मे औद्भिद्यं च मे रयिश्च मे विभु च मे प्रभु च मे बहु च मे पूयवाश्च मे नं च मे क्षुच्च मे व्रीहयश्च मे गाश्च मे तिला వాళ్ళిద్దరికి అడ్డం ఉండకూడదు. మే వనస్పతయశ్చ మే హిరణ్యం ధయశ్చ మే కృష్ణపక్షం చ మే చ మహీంద్రశ్చ మే త్వష్టవీ చ మహీంద్రశ్చ మేంతరింద్రశ్చ మే ప్రజాపతిశ్చ మహీంద్రశ్చ మే अपुंसुभ्यश्च मेऽधिपतिश्च ऐन्द्रवायवश्च मे मैत्रा शुक्रश्च मे मन्थी च महानरश्च मरुद्ग्रह मे मरुत्वतीयाश्च आदित्यश्च मे सयौश्च मे शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे ऋतुश्च मे व्रतं च मे यज्ञेन कल्पेत शाश्च मे त्रिवेदित्यौहि च मे प्राणो यज्ञेन कल्पतामपानो यज्ञमदान्वान् यज्ञेन कल्पतामात्मा यज्ञकं समाप्तम् यदक्षरपदभ्रष्टम्